अथ 94तमः सर्गः। तानि नागसहस्राणि सारोहाणि च वाजिनाम् रथानाम् त्वग्निवर्णानाम् सध्वजानाम् सहस्रशः राक्षसानाम् सहस्राणि गदापरिघयोधिनाम् काञ्चनध्वजचित्राणाम् शूराणाम् कामरूपिणाम् निहतानि शरैर्दीप्तैस्तप्तकाञ्चनभूषणैः रावणेन प्रयुक्तानि रामेणाक्लिष्टकर्मणा दृष्ट्वा श्रुत्वा च सम्भ्रान्ता हतशेषा निशाचराः राक्षस्यश्च समागम्य दीनाश्चिन्तापरिप्लुताः विधवा हतपुत्राश्च क्रोशन्त्यो हतबान्धवाः राक्षस्यः सह सङ्गम्य दुःखार्ताः पर्यदेवयन् कथम् शूर्पणखा वृद्धा कराळा निर्नतोदरी आससादवने रामम् कन्दर्पसमरूपिणम् सुकुमारम् महासत्त्वम् सर्वभूतहिते रतम् तम् दृष्ट्वा लोकवध्या सा हीनरूपा प्रकामिता कथम् सर्वगुणैर्हीना गुणवन्तम् महौजसम् सुमुखम् दुर्मुखी रामम् कामयामास राक्षसी जनस्यास्याल्पभाग्यत्वाद्वलिनी श्वेतमूर्धजा अकार्यमपहास्यम् च सर्वलोकविगर्हितम् राक्षसानाम् विनाशाय दूषणस्य खरस्य च चकारा प्रतिरूपा सा राघवस्य प्रदर्शनम् तन्निमित्तमिदम् वैरम् रावणेन कृतम् महत् वधाय सीता सा नीता दशग्रीवेण रक्षसा न च सीताम् दशग्रीवः प्राप्नोति जनकात्मजा बद्धम् बलवता वैरमक्षयम् राघवेण च वैदेहीम् प्रार्थयानन्तम् विराधम् प्रेक्ष्य राक्षसम् हतमेकेन रामेण पर्याप्तम् तन्निदर्शनम् 14 सहस्राणि रक्षसाम् भीमकर्मणा निहतानि जनस्थाने शरैरग्निशिखोपमैः खरश्च निहतः सङ्ख्ये दूषणस्त्रिशिरास्तथा शरैरादित्यसङ्काशैः पर्याप्तम् तन्निदर्शनम् हतो योजनबाहुश्च कबन्धो रुधिराशनः क्रोधान्नादम् नदन्सोऽथ पर्याप्तम् तन्निदर्शनम् जघानबलिनम् रामः सहस्रनयनात्मजम् वालिनम् मेरुसङ्काशम् पर्याप्तम् तन्निदर्शनम् ऋष्यमूकेव संश्चैव दीनो भग्नमनोरथः सुग्रीवः प्रापितो राज्यम् पर्याप्तम् तन्निदर्शनम् धर्मार्थसहितम् वाक्यम् सर्वेषाम् रक्षसाम् हितम् युक्तम् विभीषणेनोक्तम् मोहात् तस्य न रोचते विभीषणवचः कुर्याद्यदि स्म धनदानुजः श्मशानभूता दुःखार्ता नेयम् लङ्का भविष्यति कुम्भकर्णम् हतम् श्रुत्वा राघवेण महाबलम् अतिकायम् च दुर्मर्षम् लक्ष्मणेन हतम् तदा प्रियम् चेन्द्रजितम् पुत्रम् रावणो नावबुध्यते मम पुत्रो मम भ्राता मम भर्तारणे हतः इत्येष श्रूयते शब्दो राक्षसीनाम् कुले कुले रथाश्वनागाश्च हतास्तत्र तत्र सहस्रशः रणे रामेण शूरेण हताश्चापि पदातयः रुद्रो वा यदि वा विष्णुर्महेन्द्रो वा शतक्रतुः हन्ति नो रामरूपेण यदि वा स्वयमन्तकः हतप्रवीरा रामेण निराशा जीविते वयम् अपश्यन्त्यो भयस्यान्तमनाथा विलपामहे रामहस्ताद्दशग्रीवः शूरो दत्तमहावरः इदम् भयम् महाघोरम् समुत्पन्नम् न बुध्यते तम् न देवा न गन्धर्वा न पिशाचा न राक्षसाः उपसृष्टम् परित्रातुम् शक्ता रामेण संयुगे उत्पाताश्चापि दृश्यन्ते रावणस्य रणे रणे कथयन्ति हि रामेण रावणस्य निबर्हणम् पितामहेन प्रीतेन देवदानवराक्षसैः रावणस्याभयम् दत्तम् मनुष्येभ्यो न याचितम् तदिदम् मानुषम् मन्ये प्राप्तम् निःसंशयम् भयम् जीवितान्तकरम् घोरम् रक्षसाम् रावणस्य च पीड्यमानास्तु बलिना वरदानेन रक्षसा
दीप्तैस्तपोभिर्विबुधाः पितामहमपूजयन् देवतानाम् हितार्थाय महात्मा वै पितामहः उवाच देवतास्तुष्ट इदम् सर्वा महद्वचः अद्य प्रभृति लोकाम् स्त्रीन् सर्वे दानवराक्षसाः भयेन प्रभृता नित्यम् विचरिष्यन्ति शाश्वतम् दैवतैस्तु समागम्य सर्वैश्चेन्द्रपुरोगमैः वृषध्वजस्त्रिपुरः महादेवः प्रतोषितः प्रसन्नस्तु महादेवो देवानेतद्वचोऽब्रवीत् उत्पत्स्यति हितार्थम् वो नारी रक्षः क्षयावः एषा देवैः प्रयुक्ता तु क्षुद्यथा दानवान् पुरा भक्षयिष्यति नः सर्वान् राक्षसघ्नीस रावणान् रावणस्यापनीतेन दुर्विनीतस्य दुर्मतेः अयम् निष्ठानको घोरः शोकेन समभिप्लुतः तम् न पश्यामहे लोके यो नः शरणदो भवेत् राघवेणोपसृष्टानाम् कालेनेव युगक्षये नास्ति नः शरणम् किञ्चिद्भये महति तिष्ठताम् दावाग्निवेष्टितानाम् हि करेणूनाम् यथा वने प्राप्तकालम् कृतम् तेन पौलस्त्येन महात्मना यत एव भयम् दृष्टम् तमेव शरणम् गतः इतीव सर्वा रजनीचरस्त्रियः परस्परम् सम्परिरभ्य बाहुभिः विषेदुरार्तादिभयाभिपीडिता विनेदुरुच्चैश्च तदा सुदारुणम् इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 94तमः सर्गः।